ശകമൊന്ന് ഭഗവൻ മഹിമാവർണ്ണനം കുലീപിനി തീർത്ഥക്കരയിലെ ക്ഷേത്രത്തിൽ സാക്ഷാൽ വാസുദേവൻ യോഗികളുടെ മനസ്സിനെ ആനന്ദിപ്പിക്കുന്ന ഭൂമിദേവിയും ലക്ഷ്മിദേവിയും ചാമരം വീശി ദാസ്യം ചെയ്തുകൊണ്ടിരിക്കുന്ന സൃഷ്ടിസ്ഥിതി ലയങ്ങളുടെ നിയന്ത്രിതാവായ ജ്ഞാനമായി നിറയുന്ന ധ്യാനസമയത്ത് മനസ്സിൽ നിറയുന്ന ഭഗവാന്റെ സാന്നിധ്യം പ്രാർത്ഥിക്കുന്നു आवृन्दारकमापि पीलिकमिह स्रक्सूत्रनीत्यास्थितः श्रीवल्साद्भुतकौस्तुभोज्वलवपुः श्रीवासुदेवः स्वयम् श्रीमत्सङ्गममन्दिरे विहरते श्रेयःप्रदायी नृणम् शृण्वन् यद्गुणमुगृणन् यतमनायं चिन्तयन् सन्ततं तन्वन्नर्चनवन्दने भजति यो यस्यैव दास्यं गतः धन्योऽसौ मनुजः कदापि न पुनस्तन्यं जनन्याः पिबेत् तं नाधं जगतां नमामि शिरसा श्रीसङ्गमेशं हरिन् मञ्जुस्वर्णगिरीडम् शिलाभाली कच्जल्कचम् किञ्जल्कोपमचिल्लिवल्लिवल नैर्व्यञ्जत्प्रपञ्चस्थितिम् कञ्जान्तर्दलनेत्रमुन्नसमभिन्यञ्जन्मणिकुण्डलम् सञ्जल्पामृतभेन पुञ्जहसितम् सञ्चिन्तये ते मुखम् कण्ठालङ्कृतकौस्तुभम् करलगकौमोदगीकम्बुराट् कुण्ढारादिसुदर्शनाक्षघुटिकम् श्रीवल्सलक्ष्म्याङ्कितम् निक्षिप्तत्रिजगत्कृशोदरलसन्नाभिस्थनाळीकजन्यक्षो नितवेदम् आनुदतु मे खेदं तवेदं वपु प्रीतं गाढनिवीतपीतवसन सङ्गिकाञ्जीकलापादिप्राप्रपदीनी निविनिभृता पीनोरुमाराधनुम आसीदत्सनकादृतं पदयुगोवासीन धात्रीरमादासी चारितचामरम् वयमिमे त्वाम् ङ्गमाधीश्वरा पूर्वं पुष्करविष्टरः पुनरहो विष्णु पुना रुद्र इत्येवम् धूर्वहताम् पृथग् वहसि किम् सर्गस्थितिध्वंसने सृष्टं रक्षसि रक्ष रक्षितमलं संहृ कृत्यादितो दुष्टात्तिष्ठविरम्य सम्यगिति किं पित्रासि वित्रासित न्यस्तं चेतसि यद्यदद्ययतितुं निस्तन्द्रचित्तैर्नृभि श्वस्तत्स्मर्यत एव सुप्तबुधितैर्दत्तं त्वया त्वैहिकम् वित्तं वस्त्यमपत्यमित्र दयिता भृत्यादिवा भुक्तये प्रत्तं भक्तजनाय तत्तदवितुं यत्तोऽसि एनः एनः पुण्यपरम्परामिह जनौ जानातिमर्त्योन्नताम् पुण्यचिता पुरातनजनौ स्वेनादियत्नेन यान् प्रीणादिश्रवणत्वगक्षिरसनाघ्राणानि येनानिशम् प्रणयावशे बतपशौ देये दयार्द्रे दृशौ युर्यमयो घनोऽस्त्यपघनो रायोम्बुधारा समा जाया पुत्रमुखा जनाश्च बहवः यद्यपि मायूरच्छदवत्तथापि मम भून्मालिन्यमन्यत्र मा प्रहिते बिभृष्वनयने स्फीतानुकम्पाघने हीनप्रायमलैरितोऽन्यदफलं जानद्भिरेवाखिलम् ध्यानप्राघुणिकीकृतं यदतसी सूनप्रभं योगिभिः येन पावनता सुधाक्तशभृद्भानुप्रकाशांशु संव्यानप्रावृतमीक्षितुं तव वपु प्राणप्रयाणे वृणे